नमस्कारः। अस्माकं संस्कृत अध्ययनकेन्द्र सेण्ट्रल् फॉर संस्कृत लर्निङ्ग् इत्यस्य उपक्रमस्य आरम्भः जातः 2022 इति वर्षे। 2022 श्रावणपूर्णिमादिने इत्युक्ते विश्वसंस्कृते दिने एव अस्माकं केन्द्रस्य आरम्भः जातः। तस्मात् पूर्वमपि अस्माकं IIT मध्ये अस्माकं कार्यक्रमं संस्कृतकार्यक्रमं तु आसन् एव। 2019 मार्च् मासे एव अस्माकं प्रथमसम्भाषणशिबिरं तस्मिन् समये अत्र अभवत्। श्रीकुमार महोदयः आगत्य अत्र केवलं 10 छात्राणां कृते संस्कृतसम्भाषणशिबिरं कृतवान्। तस्मिन् समये केवलं 10 छात्राः एव आसन् अस्माकं कक्ष्यायां। प्रतिदिनं नियमितरूपेण सार्धसप्तवादने 10 छात्राः 10 दिनस्य शिबिरस्य कृते आगतवन्तः। तदनन्तरम् अस्माकं कोविड् आगतम्, अतः सर्वं किञ्चित् विलम्बः जातः। 2022 मध्ये अस्माकं IIT मध्ये सेण्ट्रल् संस्कृत यूनिवर्सिटी दीक्षा परीक्षायाः कृते डिप्लोमा सर्टिफिकेट् कोर्स् आरम्भः जातः। प्रणवः कुत्र अस्ति? प्रणवः एव अस्माकं प्रथमशिक्षकः। तस्मिन् समये गणेश रामकृष्णन् महोदयः, डॉक्टर गणेश रामकृष्णन् केन्द्र IIT मध्ये कंप्यूटर साइंस विभागे प्रोफेसर् अस्ति। अद्य कार्यक्रमे आगतवान्, किन्तु व्यस्तः आसीत्, अतः बहिः गतवान्। अद्य गणेश रामकृष्ण महोदयस्य कारणेनैव अस्माकं केन्द्रस्य आरम्भः जातः। तस्मिन् वर्षे सार्ध 100 छात्राः संस्कृतं पठितुं पञ्जीकरणं कृतवन्तः IIT मध्ये। तस्मिन् समये वयं चिन्तितवन्तः केवलम् एतस्य कृते किञ्चित् अभियानं वयं कुर्मः, अतः 100 मुखेषु संस्कृतम् इति वयं चिन्तितवन्तः। 10 मुखेषु संस्कृतं पूर्वं, तदनन्तरं 100 मुखेषु संस्कृतं। तस्मिन् कक्षायाम् अस्माकं छात्रः अस्ति डॉक्टर नीरज महोदयः। 100 मुखेषु संस्कृतम् इति अहमपि तस्मिन् कक्षायां छात्रः एव आसम्। तदनन्तरम् एकवर्षस्य अनन्तरं 100 छात्राः सन्ति एव ये संस्कृतं पञ्जीकरणसमये सार्ध 100, किन्तु परीक्षां लिखित्वा ये उत्तीर्णाः सन्ति किञ्चित् न्यूनमेव अभवत्, 100 जनाः अभवन्। तदनन्तरं वयं चिन्तितवन्तः किमर्थं वै शुड् बि लिमिटेड् टु जस्ट् 100 स्टूडेण्ट्स्, वी शुड् गो बियाण्ड्। अतः गोविन्दः, सन्दीपः, अभिषेकः अस्माकं कार्यकर्तारः, प्रणवः तु अस्माकं शिक्षकः एव, मिलित्वा वयं चिन्तितवन्तः 100 मुखेषु संस्कृतम् इति करणीयम्। तद् आरम्भः जातः 2023 जनवरी मध्ये। इदानीं तु पवै मध्ये, अस्माकं पवै मध्ये सार्ध 1,000 जनाः संस्कृतं पठन्तः सन्ति। अस्माकं केन्द्रे IIT केन्द्रमस्ति। इंडियन् इंस्टिट्यूट ऑफ मैनेजमेंट मध्ये अस्माकं कक्ष्याः इदानीं प्रचलन्तः सन्ति। हीरानन्दानी फाउंडेशन स्कूल, अय्यप्पा मन्दिरं, चन्द्रभान शर्मा कॉलेज, सर्वत्र संस्कृतवातावरणम् इति अस्माकं केन्द्रस्य लक्ष्यमेव। गतवर्षे आरभ्य डॉक्टर नीरज महोदयः अस्माकं केन्द्रस्य फेसिलिटेटर् इति रूपेण आगतवान्। तदनन्तरम् इतोपि वृद्धिः अभवत्। इदानीं तु वयं चिन्तयामः केवलं 100 किमर्थम् इति, 10,000 करणीयः इति चिन्तनमस्ति, किन्तु 10,000 कृते रिसोर्सस् किञ्चित् अधिकम् आवश्यकं। तद् इदानीं प्लानिङ्ग् रूपे एव अस्ति। किन्तु दिस् इस् द 3rd year of our center at IIT Bombay, and we have also started other centers in the institutes nearby, including IIM Bombay. The whole plan is to have a Samskrita Vatavaranam within IIT Bombay. Is very much required, because every civilization is one generation away from extinction. यदि वयं न आचरामः चेत् अस्माकं next generation पश्यन्ति अपि न अस्माकं जीवनस्य what is it about our Samskriti, about our samskara, about our Samskritam. That is the whole purpose of this. And there are a lot of volunteers here, because of which we are standing here and having a program. And there are people like Raja Raman ji, Madhura ji, staying outside the campus, who are also closely connected with us. They are also ensuring that we are teaching Sanskritam to the next generation children. So standard 5, 4, 5, 6 in schools like Kendri Vidyalaya, Powai English High School. We are teaching children. Around 600 students are right now learning Sanskritam, other than whatever they learn in the campus in the syllabus. So this is the Ruparek of our Karikram. So Center for Sanskrit Learning is not just about the nerve center and the kernel is IITB. But what we want to do is entire Powai region, we want to make it a kind of a Samskrita Gramaha, and we want to be seen
in the world record that there are 1,000+ people who are speaking Sanskritam here. Sanskritena vadeyu, Sanskritena chintanam iti asmakam lakshya. Dhanyawad.